नृसिंहस्य श्रियं दिशतु मे नखः स्वभक्ताभीष्टदानाय समुपात्तदशाकृतेः वस्तुस्तुतं सुरस्तो मयि अस्तु शस्तं मया स्तुतं मस्तु हस्तं प्रस्तुताय श्रुतिमस्तक विश्रुतम् श्रीमदानन्दतीर्थेन्दु भासनं मम मानसे आशासे साधु शब्दार्थ सरिदिशाभिवृद्धये श्रीराघवेन्द्ररत्नानां रसनारङ्गनर्तकी शब्दाम्बुधिशरज्योत्स्ना शरणं मम शारदा श्लाघ्या त्रैविक्रमसरस्वती सुवर्णयोगसन्दृश्या वरा वज्रमणिर्यथा वाणी पाणितलासक्त वीणारवविडम्बिनी नानाप्रबन्धचतुरा भाति नारायणार्यगीः वृन्दारवनमन्दार मकरन्दसहोदरी विश्रुता विजयं दद्याद् व्यासतीर्थार्यभारती सूत्र पदार्थोपन्यासमाकर्ण्य मान्यपि व्यासराजस्य भजते दासतां को न को विदः चतुष्षष्टिकलाविद्याजुषे विद्वन्महोमुषे जयेन्द्रज्योतिषे कुर्यां वन्दनानि यशोजुषे सुधेन्द्रयोगिनं सेवे साधुसात्कृतसम्पदं सगद्यपद्यनिर्माण विद्यायाः परमं पदम् श्रीमतो राघवेन्द्रस्य नमामि पदपङ्कजे कामिताशेषकल्याण कलनाकल्पपादपौ किं पुनस्तं नौमि देशिकं यो विस्तीर्णां रामकथां श्रद्धराभिः समग्रहीत् मूकोऽपि यत्प्रसादेन मुकुन्दशयनायते राजराजायते रिक्तो राघवेन्द्रं तमाश्रये प्रसाद्य नरपञ्चास्यं प्राप्तं वैदुष्यमद्भुतं येन लक्ष्मी नृसिंहेन तातपादं तमाश्रये
पापौघरसनां पावयाम्यहं गुर्वन्तर्यामि भगवत् स्तुति गंगाम्बुमज्जनात् कलये कवनं किंचित् कवीनां सहवासतः पाटीरगिरिसान्निध्यात् निम्बद्रुरिव सौरभम् दृष्टं गुरुप्रसदनम् अदृष्टं च फलं कृतेः यथा स्विष्टकृतो ब्रह्मसूत्राद्य प्रणवस्य च श्रेयांसि शयते को वा प्रसादेन विना गुरोः कैवल्यमिव गोविन्द कारुण्येन विना जनः कविता फलमन्यत् किं गुरूणां गुणवर्णनात् अपवर्गं विनान्यत् किं ब्रह्मजिज्ञासने फलम् संगात विमलं कवनं मम कलुषं वारि कतकरजसा किं न निर्मलम् रमणीयापि कविता न हृद्या यदि असत्परा निसर्गमधुरा दुष्टजिह्वा सत्येव शर्करा अभव्यमपि मे काव्यं सेव्यं गुरुगुणाश्रयं घनाघनगतं वारि यथा लवणवारिधेः अदोषाप्यगुणेत्युक्तिः त्यक्तुं युक्ता न मे बुधैः पतिव्रता गुणेत्येव पत्या किं त्यज्यते प्रिया गुणवद्दृश्यं सर्वैः सर्वार्थदायकं परं ब्रह्मेव यत्काव्यं श्रुत्युक्तं तत्तु दुर्लभम् काव्ये गवेषति कश्चित् दोषमेव गुणं परः पिचुमन्दं यथा काकः पिकश्चूतलतां यथा अस्मद्गुरूणाम् आधिक्यं कविः को वानुवर्णयेत् तथापि तत्प्रसादेन भक्त्या किञ्चिद्वदाम्यहम् देवानामिव देवेन्द्रो यो दत्त इव योगिनां दुग्धाब्धिरिव सिन्धूनां गुरूणामिव पूर्णधीः तेजस्वी शीतांशुरिव शीतलः यस्सिन्धुरिव गंभीरो धराधर इव स्थिरः
तामेव शास्त्राणां परिशीलने विविधग्रन्थकरणे यो सहायः समाश्रितः वेदव्रजावनोद्युक्तं विद्यादेवी विलोक्ययं व्यस्मरद्बहुरूपेण तपस्यन्तं समीरणम् कलिकालकलालून मूलजालकलालता यद्वागमृतसेकेन पुनः संजात पल्लवा ललाटरेखादम्भेन बिरुदाक्षरशालिनः जयस्तम्भायिता यस्य प्रतिधीराः पराजिताः श्रोतॄणां श्रवणान्यासन् यद्वागमृतसेवया नित्यानि तदयोग्यत्वात् न तथा हीन्द्रियान्तरम् प्रतीपविद्वत्पाथोधि मथनोत्सव चुञ्चुना वादमन्दरशैलेन येनावापि यशोमृतम् हिरण्यगर्भमूर्तिस्थ पुरुषस्येव यद्यशः ततो बहिः प्रसृमरं राजते रौप्यसम्पुटम् गुरुराद्यस्वसिद्धान्त प्रतिष्ठापनपण्डितम् श्रुत्वायं व्यासनिकटे निश्चिन्त इव वर्तते गोपायति दृढं यस्मिन्नवनी देवताकुलं शयानशेषशय्यायां निद्रात्येव हरिश्चिरम् पदे पदे प्रपन्नानां सम्पदस्मृतिसम्भवे परीभावप्रदे यस्मिन् शैले शेतेनु शङ्करः व्याख्यां प्रख्याप्य विख्यातौ सङ्ख्यावत्सु यदीरितां सुरलोके सुरगुरुः पाताले फणिनां पतिः चित्ते चेन्मृदुता शिरीषसदृशे हय्यङ्गवीनं शिला गाम्भीर्यं यदि यस्य सोन्धुरुदधिः शास्त्रेषु चेत् पाण्डिति आचार्यो विबुधेषितुः कलयते विद्यार्थिताम् आदरात् औदार्यं यदि कल्पपादपमुखाः सम्भावयन्तेऽर्थिताम् तस्मान्महामहिम्नेऽस्मै मनःस्पृहयते मम तद्गौरवेण मत्काव्यम्
अङ्गीकुर्वन्तु सज्जनाः। श्रीमत्कश्यपवंशवार्धिशशिनः षड्दर्शनीवल्लभ श्रीलक्ष्मीनरसिंहवित्तविदुषः श्रीवेङ्कटाम्बामणौ जाते नार्यदयासुधामयगिरा नारायणेनोदिते काव्ये चारुणि राघवेन्द्रविजये सर्गो विभात्यादिमः। इति कविकुलतिलकेन श्रीनारायणाचार्येण विरचिते श्रीराघवेन्द्रविजये प्रथमः सर्गः समाप्तः।